हरि ओम श्री गणेशाय नमः। श्री महालक्ष्मी नमः। हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रामिरणमयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी जुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्राजलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णान्तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नशतां त्वा वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायांश्च बाह्या अलक्ष्मीः उपैतुमान् देवसखकीर्तिश्च मणिना सह प्रादुर्भूतो सुराष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामला ज्येष्ठां लक्ष्मीन्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वानिर्डूतमे गृहात् गन्धद्वारान् दुरादर्शान् नित्यपुष्टाङ्करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं मनसः काममाकुतिं वाच सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासे मे कुले मातरं पद्ममालिनीम् आपस्रजन्तु स्निग्धानि चिक्लितवसमे गृहे निच देवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रामिरणमयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यष्करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान् विन्देयं पुरुषानहं यशुचिः प्रयतो भूत्वा जुहुयाद्दाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रामिरणमयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी जुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्राजलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णान्तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नशतां त्वा वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायांश्च बाह्या अलक्ष्मीः उपैतुमान् देवसखकीर्तिश्च मणिना सह प्रादुर्भूतो सुराष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामला ज्येष्ठां लक्ष्मीन्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वानिर्डूतमे गृहात् गन्धद्वारान् दुरादर्शान् नित्यपुष्टाङ्करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं मनसः काममाकुतिं वाच सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासे मे कुले मातरं पद्ममालिनीम् आपस्रजन्तु स्निग्धानि चिक्लितवसमे गृहे निच देवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रामिरणमयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यष्करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान् विन्देयं पुरुषानहं यशुचिः प्रयतो भूत्वा जुहुयाद्दाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रामिरणमयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी जुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्राजलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णान्तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नशतां त्वा वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायांश्च बाह्या अलक्ष्मीः उपैतुमान् देवसखकीर्तिश्च मणिना सह प्रादुर्भूतो सुराष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे
क्षुत्पिपासामला ज्येष्ठां लक्ष्मीन्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वानिर्डूतमे गृहात् गन्धद्वारान् दुरादर्शान् नित्यपुष्टाङ्करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपौवये श्रियं मनसः काममाकुतिं वाच सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासे मे कुले मातरं पद्ममालिनीम् आपस्रजन्तु स्निग्धानि चिक्लितवसमे गृहे निच देवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रामिरण्मयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यष्करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान्विन्देयं पुरुषानहं यशुचिः प्रयतो भूत्वा जुहुयाद्दाज्यमन्वहं सूक्तं पञ्चदशर्चञ्च श्रीकामः सततं जपेत्। हरि ओं हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रामिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपौवये श्रीर्मा देवी जुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्राजलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णान्तामिहोपौवये श्रियं चन्द्रां प्रभासा यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नशतां त्वा वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायांश्च बाह्या अलक्ष्मीः उपैतुमान् देवसखकीर्तिश्च मणिना सह प्रादुर्भूतो सुराष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामला ज्येष्ठां लक्ष्मीन्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वानिर्डूतमे गृहात् गन्धद्वारान् दुरादर्शान् नित्यपुष्टाङ्करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपौवये श्रियं मनसः काममाकुतिं वाच सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासे मे कुले मातरं पद्ममालिनीम् आपस्रजन्तु स्निग्धानि चिक्लितवसमे गृहे निच देवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रामिरण्मयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यष्करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान्विन्देयं पुरुषानहं यशुचिः प्रयतो भूत्वा जुहुयाद्दाज्यमन्वहं सूक्तं पञ्चदशर्चञ्च श्रीकामः सततं जपेत्। हरि ओं हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रामिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपौवये श्रीर्मा देवी जुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्राजलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णान्तामिहोपौवये श्रियं चन्द्रां प्रभासा यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नशतां त्वा वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायांश्च बाह्या अलक्ष्मीः उपैतुमान् देवसखकीर्तिश्च मणिना सह प्रादुर्भूतो सुराष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामला ज्येष्ठां लक्ष्मीन्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वानिर्डूतमे गृहात् गन्धद्वारान् दुरादर्शान् नित्यपुष्टाङ्करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपौवये श्रियं मनसः काममाकुतिं वाच सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासे मे कुले मातरं पद्ममालिनीम् आपस्रजन्तु स्निग्धानि चिक्लितवसमे गृहे निच देवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रामिरण्मयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यष्करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान्विन्देयं पुरुषानहं यशुचिः प्रयतो भूत्वा जुहुयाद्दाज्यमन्वहं सूक्तं पञ्चदशर्चञ्च श्रीकामः सततं जपेत्।
हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रामिरणमयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपवये श्रीर्मा देवी जुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्राजलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णान्तामिहोपवये श्रियं चन्द्रां प्रभासा यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नशतां त्वा वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायांश्च बाह्या अलक्ष्मीः उपैतुमान् देवसखकीर्तिश्च मणिना सह प्रादुर्भूतो सुराष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामला ज्येष्ठां लक्ष्मीन्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वानिर्डूतमे गृहात् गन्धद्वारान् दुरादर्शान् नित्यपुष्टाङ्करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपवये श्रियं मनसः काममाकुतिं वाच सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वास मे कुले मातरं पद्ममालिनीम् आपस्रजन्तु स्निग्धानि चिक्लितवसमे गृहे निच देवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रामिरणमयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यष्करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान्विन्देयं पुरुषानहं यशुचिः प्रयतो भूत्वा जुहुयाद्दाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रामिरणमयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपवये श्रीर्मा देवी जुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्राजलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णान्तामिहोपवये श्रियं चन्द्रां प्रभासा यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नशतां त्वा वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायांश्च बाह्या अलक्ष्मीः उपैतुमान् देवसखकीर्तिश्च मणिना सह प्रादुर्भूतो सुराष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामला ज्येष्ठां लक्ष्मीन्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वानिर्डूतमे गृहात् गन्धद्वारान् दुरादर्शान् नित्यपुष्टाङ्करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपवये श्रियं मनसः काममाकुतिं वाच सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वास मे कुले मातरं पद्ममालिनीम् आपस्रजन्तु स्निग्धानि चिक्लितवसमे गृहे निच देवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रामिरणमयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यष्करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान्विन्देयं पुरुषानहं यशुचिः प्रयतो भूत्वा जुहुयाद्दाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रामिरणमयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपवये श्रीर्मा देवी जुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्राजलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णान्तामिहोपवये श्रियं चन्द्रां प्रभासा यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नशतां त्वा वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायांश्च बाह्या अलक्ष्मीः उपैतुमान् देवसखकीर्तिश्च मणिना सह
प्रादुर्भूतोऽसुराष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलाज्येष्ठां लक्ष्मीन्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वानिर्डूतमे गृहात् गन्धद्वारान् दुरादर्शान् नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपौवये श्रियं मनसः काममाकुतिं वाच सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासे मे कुले मातरं पद्ममालिनीम् आपस्रजन्तु स्निग्धानि चिक्लितवसमे गृहे निच देवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रामिरण्मयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यष्करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमदपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान्विन्देयं पुरुषानहं यशुचिः प्रयतो भूत्वा जुहुयाद्दाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। हरि ओं हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रामिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपौवये श्रीर्मा देवी जुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्राजलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णान्तामिहोपौवये श्रियं चन्द्रां प्रभासा यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नशतां त्वा वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायांश्च बाह्या अलक्ष्मीः उपैतुमान् देवसखकीर्तिश्च मणिना सह प्रादुर्भूतोऽसुराष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलाज्येष्ठां लक्ष्मीन्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वानिर्डूतमे गृहात् गन्धद्वारान् दुरादर्शान् नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपौवये श्रियं मनसः काममाकुतिं वाच सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासे मे कुले मातरं पद्ममालिनीम् आपस्रजन्तु स्निग्धानि चिक्लितवसमे गृहे निच देवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रामिरण्मयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यष्करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमदपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान्विन्देयं पुरुषानहं यशुचिः प्रयतो भूत्वा जुहुयाद्दाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। हरि ओं हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रामिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपौवये श्रीर्मा देवी जुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्राजलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णान्तामिहोपौवये श्रियं चन्द्रां प्रभासा यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नशतां त्वा वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायांश्च बाह्या अलक्ष्मीः उपैतुमान् देवसखकीर्तिश्च मणिना सह प्रादुर्भूतोऽसुराष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलाज्येष्ठां लक्ष्मीन्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वानिर्डूतमे गृहात् गन्धद्वारान् दुरादर्शान् नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपौवये श्रियं मनसः काममाकुतिं वाच सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासे मे कुले मातरं पद्ममालिनीम् आपस्रजन्तु स्निग्धानि चिक्लितवसमे गृहे निच देवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रामिरण्मयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यष्करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह
ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान्विन्देयं पुरुषानहं यशुचिः प्रयतो भूत्वा जुहुयाद्दाज्यमन्वहं सूक्तं पञ्चदशर्चञ्च श्रीकामः सततं जपेत्। हरि ओं हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रामिरणमयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपवये श्रीर्मा देवी जुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्राजलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णान्तामिहोपवये श्रियं चन्द्रां प्रभासाय ससा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नशतां त्वा वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायांश्च बाह्या अलक्ष्मीः उपैतुमान् देवसखकीर्तिश्च मणिना सह प्रादुर्भूतो सुराष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामला ज्येष्ठां लक्ष्मीन्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वानिर्डूदमे गृहात् गन्धद्वारान् दुरादर्शान् नित्यपुष्टाङ्करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपवये श्रियं मनसः काममाकुतिं वाच सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासे मे कुले मातरं पद्ममालिनीम् आपस्रजन्तु स्निग्धानि चिक्लितवसमे गृहे निच देवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रामिरणमयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यष्करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान्विन्देयं पुरुषानहं यशुचिः प्रयतो भूत्वा जुहुयाद्दाज्यमन्वहं सूक्तं पञ्चदशर्चञ्च श्रीकामः सततं जपेत्। हरि ओं हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रामिरणमयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपवये श्रीर्मा देवी जुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्राजलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णान्तामिहोपवये श्रियं चन्द्रां प्रभासाय ससा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नशतां त्वा वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायांश्च बाह्या अलक्ष्मीः उपैतुमान् देवसखकीर्तिश्च मणिना सह प्रादुर्भूतो सुराष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामला ज्येष्ठां लक्ष्मीन्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वानिर्डूदमे गृहात् गन्धद्वारान् दुरादर्शान् नित्यपुष्टाङ्करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपवये श्रियं मनसः काममाकुतिं वाच सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासे मे कुले मातरं पद्ममालिनीम् आपस्रजन्तु स्निग्धानि चिक्लितवसमे गृहे निच देवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रामिरणमयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यष्करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान्विन्देयं पुरुषानहं यशुचिः प्रयतो भूत्वा जुहुयाद्दाज्यमन्वहं सूक्तं पञ्चदशर्चञ्च श्रीकामः सततं जपेत्। हरि ओं हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रामिरणमयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपवये श्रीर्मा देवी जुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्राजलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णान्तामिहोपवये श्रियं चन्द्रां प्रभासाय ससा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नशतां त्वा वृणे
आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायांश्च बाह्या अलक्ष्मीः उपैतुमान् देवसखकीर्तिश्च मणिना सह प्रादुर्भूतो सुराष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलाज्येष्ठां लक्ष्मीन्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वानिर्डूदमे गृहात् गन्धद्वारान् दुरादर्शान् नित्यपुष्टाङ्करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपौवये श्रियं मनसः काममाकुतिं वाच सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासे मे कुले मातरं पद्ममालिनीम् आपस्रजन्तु स्निग्धानि चिक्लितवसमे गृहे निच देवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रामिरण्मयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यष्करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमदपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान्विन्देयं पुरुषानहं यशुचिः प्रयतो भूत्वा जुहुयाद्दाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। हरि ओं हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रामिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपौवये श्रीर्मा देवी जुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्राज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णान्तामिहोपौवये श्रियं चन्द्रां प्रभासा यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नशतां त्वा वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायांश्च बाह्या अलक्ष्मीः उपैतुमान् देवसखकीर्तिश्च मणिना सह प्रादुर्भूतो सुराष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलाज्येष्ठां लक्ष्मीन्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वानिर्डूदमे गृहात् गन्धद्वारान् दुरादर्शान् नित्यपुष्टाङ्करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपौवये श्रियं मनसः काममाकुतिं वाच सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासे मे कुले मातरं पद्ममालिनीम् आपस्रजन्तु स्निग्धानि चिक्लितवसमे गृहे निच देवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रामिरण्मयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यष्करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमदपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान्विन्देयं पुरुषानहं यशुचिः प्रयतो भूत्वा जुहुयाद्दाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। हरि ओं हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रामिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपौवये श्रीर्मा देवी जुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्राज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णान्तामिहोपौवये श्रियं चन्द्रां प्रभासा यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नशतां त्वा वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायांश्च बाह्या अलक्ष्मीः उपैतुमान् देवसखकीर्तिश्च मणिना सह प्रादुर्भूतो सुराष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलाज्येष्ठां लक्ष्मीन्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वानिर्डूदमे गृहात् गन्धद्वारान् दुरादर्शान् नित्यपुष्टाङ्करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपौवये श्रियं मनसः काममाकुतिं वाच सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासे मे कुले मातरं पद्ममालिनीम् आपस्रजन्तु स्निग्धानि चिक्लितवसमे गृहे निच देवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रामिरण्मयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यष्करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह
ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान्विन्देयं पुरुषानहं यशुचिः प्रयतो भूत्वा जुहुयाद्दाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। हरि ओं हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रामिरणमयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मादेवीजुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्राज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णान्तामिहोपह्वये श्रियं चन्द्रां प्रभासा यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नशतां त्वा वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायांश्च बाह्या अलक्ष्मीः उपैतुमान् देवसख कीर्तिश्च मणिना सह प्रादुर्भूतो सुराष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामला ज्येष्ठां लक्ष्मीन्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वानिर्डूदमे गृहात् गन्धद्वारान् दुरादर्शान् नित्यपुष्टाङ्करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं मनसः काममाकुतिं वाच सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासे मे कुले मातरं पद्ममालिनीम् आपस्रजन्तु स्निग्धानि चिक्लितवसमे गृहे निच देवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रामिरणमयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यष्करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान्विन्देयं पुरुषानहं यशुचिः प्रयतो भूत्वा जुहुयाद्दाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। ओम श्री महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। श्री महालक्ष्मी नमः। नमस्ते। आप सभी को प्रार्थना है कि कृपया इस वीडियो को लाइक करें, एक छोटा सा कमेंट करें और मेरे इस केदार सीकर सनातन संस्कार चैनल को फॉलो भी करें, सब्सक्राइब करें। आभार आभार आभार। धन्यवाद।